स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्ति शान्ति शान्तिः। नमो ब्रह्मणे, नमो अस्मग्नये, नमः पृथिव्यै, नमो ओषधीभ्यः, नमो वाचे, नमो वाचस्पतये, नमो विष्णवे बृहते करोमि। ॐ शान्ति शान्ति शान्तिः। सर्वासिञ्चामि युषा प्रजामायुषरञ्च। ॐ शान्ति शान्ति शान्तिः। गङ्गामानसमेत रामलिङ्गेश्वर स्वामी सम्पूर्ण अनुग्रहणाक्ष सिद्धिरस्तु, शान्तिरस्तु, पुष्टिरस्तु, आयुष्यमस्तु, आरोग्यमस्तु, स्वस्तिरस्तु। श्री वन्देश्वर स्वामी देवता अनुग्रहेण राज्याधिकार योग्यता प्रसादस्थितं परिपूर्ण आरोग्यता प्राप्तितं कारागारादि बन्ध विमुक्ति द्वारा शनेश्वर स्वामी सम्पूर्ण अनुग्रहणाक्ष सिद्धिरस्तु। तथास्तु, तथास्तु, तथास्तु। ॐ अभिवस्राः सुरसना निराविजे सुराः भूयमानः अभिचन्द्रावर्तवेनो हरिर्विस्वान् रजनो देवसोमा। सम्पूर्ण राज्याधिकारी योग्यता प्रसाद सिद्धिरस्तु। ॐ। ఒకసారి మా క్షేత్రానికి. చెప్పారు, చెప్పారు. ॐ हर्या। अन्तरायाय सर्वस्तोमोजरात्रमुत्तममहर्भवति, सर्वस्याद्यै सर्वसिद्ध्यै सर्वमेव आप्नोति, सर्वं जयति, शतमानं भवति शतायुः पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। మన నారాయణ రెడ్డి గారు ఎప్పుడు మీ గురించి ఆలోచిస్తున్నారు. ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नीता प्रणतास्पदां ह्रीङ्कारासनगर्भितां रसिकां सौः क्लीं कलां बिभ्रतीं सुवर्णाकारधारिणीं वरदां धौताञ्जनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशपदां त्रिभुजामुज्ज्वलाम्। तस्मै ब्रह्म ब्रह्मा च आयुर्कीर्तिं प्रजां ददतु। नवो नवो भवति जायमानोऽन्नां केतुरसामेत्यग्रे आहं देवेभ्यो विदधात्यायन् प्रचन्द्रमा स्थिरति दीर्घमायुः। श्रीर्वर्षस्यमायुष्यमारोग्यमाविधात् शोभामानं महीयते। धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। रोचनो रोचमानं शोभन शोभमानं कल्याण आयुष्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। श्री पूरा लक्ष्मी परिपूर्ण योग्यता फलसिद्धिरस्तु, तथास्तु।